अतुलितबलधामं स्वर्णशैलाभदेहम् दनुजवनकृशानां ज्ञानिनामग्रगण्यं सकलगुणनिधानं वानराणामधीशम् रघुपतिप्रियभक्तं वातजातं नमामि घोष्पदीकृतवारासीं मसकीकृतराक्षसं रामायणमहामाला रत्नं वन्दे अनिलात्मजम् यत्र यत्र रघुनाथकीर्तनं तत्र तत्र कृतमस्तकाञ्जलिं भाष्पवारि परिपूर्णलोचनम् मारुतिं नमत राक्षसान्तकम् ॐ अस्य श्रीहनुमद्बडबालना स्तोत्रमन्त्रस्य श्रीरामचन्द्र ऋषिः श्रीबडबालना हनुमान्देवता मम समस्तरोगप्रशमनार्थम् आयुरारोग्यैश्वर्याभिवृद्ध्यर्धं समस्तपापक्षयार्धम् श्रीसीतारामचन्द्रप्रीत्यर्थं हनुमद्बडबालनास्तोत्रजपमहं करिष्ये ॐ ह्रां ह्रीं ॐ नमो भगवते श्रीमहाहनुमते सकल प्रकटपराक्रमसकलदिग्मण्डल यशो वितार वज्रदेह रुद्रावतार लङ्कापुरी दहन उमा अनलमन्त्रबुददिबन्धन सीता कृतान्तकसीतास्वासन वायुपुत्र प्राकार सुग्रीव सहाय कारण पर्वतोत्पाटन कुमारब्रह्मचारीन् गम्भीरनाद सर्वपापवारण सर्वज्वरोच्चाटन दाकिनी विध्वंसन ॐ ह्रां ह्रीं ॐ नमो भगवते महावीराय सर्वदुःखनिवारणाय ग्रहमण्डल सर्वभूतमण्डल काहिकज्वर द्व्याहिकज्वर त्र्याहिकज्वर चातुर्दिकज्वर सन्तापज्वर विषमज्वर तापज्वर महेश्वरज्वर वैष्णवज्वरान् छिन्दि यक्ष राक्षसभूतप्रेतपिशाचान् उच्छाटय उच्छाटय ॐ ह्रां क्रीं नमो भगवते श्री महाहनुमते ॐ ह्रां ह्रीं ह्रूं ह्रैं ह्रौं ह्रः आं हां हां ॐ सौं येहि ॐ हं हं ॐ हं ॐ नमो भगवते श्रीमहानुमते श्रवणचक्षुर्भूतानां शाकिनी ढाकिनी विषमदुष्टानां सर्वविषं हर हर आकाशं भुवनं भेदय भेदय छेदय छेदय मारय मारय शोषय सोषय मोहय मोहय ज्वालय ज्वालय प्रहारय प्रहारय सकलमायां भेदय भेदय ॐ ह्रां ह्रीं ॐ नमो भगवते महाहनुमते सर्वग्रहोच्छाटनपरबलं क्षोभय क्षोभय सकलबन्धनमोक्षणं कुरु कुरु शिरशूल गुल्मशूल सर्वशूलान् निर्मूलय निर्मूलय नागपाशानन्तवासुकी तक्षककर्कोटककालीयान् यक्षगुल जिलगत विलगत रात्रिञ्चर दिवाचर सर्पान्निर्विषं कुरु कुरु स्वाहा राजभय चोरभय परयन्त्र परमन्त्र परतन्त्र परविद्या छेदय छेदय स्वमन्त्र स्वयन्त्र स्वविद्याः प्रकटय प्रकटय सर्वारिष्टान्नाशय नाशय सर्वशत्रून्नाशय नाशय असाध्यं साधय साधय हूं पट् स्वाहा अतुलितबलधामम् स्वर्णशैलाभदेहं दनुजवनकृशानां ज्ञानिनामग्रगण्यं सकलगुणनिधानम् वानराणामधीशम् रघुपतिप्रियभक्तं वातजातं नमामि घोष्पदीकृतवारासीं मसकीकृतराक्षसं रामायणमहामाला रत्नं वन्दे अनिलात्मजम् यत्र यत्र रघुनाथकीर्तनं तत्र तत्र कृतमस्तकाञ्जलिम् भाष्पवारि परिपूर्णलोचनम् मारुतिं नमत राक्षसान्तकम् ओम् अस्य श्रीहनुमद्बडबालना स्तोत्रमन्त्रस्य श्रीरामचन्द्र ऋषिः श्रीबडबालना हनुमान् देवता मम समस्तरोगप्रशमनार्थम् आयुरारोग्यैश्वर्याभिवृद्ध्यर्धं समस्तपापक्षयार्थं श्रीसीतारामचन्द्रप्रीत्यर्थं हनुमद्बडबालनास्तोत्रजपमहं करिष्ये ॐ ह्रां ह्रीं ॐ नमो भगवते श्रीमहाहनुमते प्रकटपराक्रमसकलदिग्मण्डल यशोवितानधवलीकृतजगत्रतय वज्रदेहरुद्रावतार लङ्कापुरी दहन उमा अनलमन्त्रबुददिबन्धन दशशिरः कृतान्तकसीतास्वासनवायुपुत्र अञ्जनीगर्भसम्भूत श्रीरामलक्ष्मणानन्दकर कपिसैन्यप्राकारसुग्रीवसहायकारण पर्वतोत्पाटन कुमारब्रह्मचारीन् गम्भीरनाद सर्वपापवारण सर्वज्वरोच्चाटन दाकिनी विध्वंसन ॐ ह्रां ह्रीं ॐ नमो भगवते महावीराय सर्वदुःखनिवारणाय ग्रहमण्डल सर्वभूतमण्डल सर्वपिशाचमण्डलोच्चाटन भूतज्वरैकाहिकज्वर द्वाहिकज्वर त्र्याहिकज्वर चातुर्धिकज्वर सन्तापज्वर विषमज्वर तापज्वर महेश्वरज्वर वैष्णवज्वरान् छिन्दि यक्ष राक्षसभूतप्रेतपिशाचान् उच्छाटय उच्छाटय ॐ ह्रां ह्रीं नमो भगवते महाहनुमते ॐ ह्रां ह्रीं ह्रूं ह्रैं ह्रौं ह्रः आं हां हां ॐ सौं ये नमो भगवते श्रीमहानुमते श्रवणचक्षुर्भूतानां शाकिनी धाकिनी विषमदुष्टानां सर्वविषं हर हर आकाशं भुवनं भेदय भेदय छेदय छेदय मारय मारय शोषय सोषय मोहय मोहय ज्वालय ज्वालय प्राहारय प्राहारय सकलमायां भेदय भेदय ॐ ह्रां ह्रीं ॐ नमो भगवते महाहनुमते परबलं क्षोभय क्षोभय सकलबन्धनमोक्षणं కురుకురు శిరూల గుల్మసూల సర్వూలా నిర్మూలయ నిర్మూలయ నాగపాశానంత తక్షక తక్షకర్కోటక కాళీయాన్ యక్షల జిలగత బిలగత రాత్రి దివాచర సర్పాన్నిర్విషం కరు స్వాహ राजभय चोरभय परयन्त्र परमन्त्र परतन्त्र छेदय छे स्वमन्त्र स्वयन्त्र स्वविद्याः प्रकटय प्रकटय सर्वारिष्ठान्नाशय नाशय सर्वशत्रून्नाशय नाशय असाध्यं साधय साधय स्वाहा अतुलितबलधामं स्वर्णशैलाभदेहं दनुजवनकृशानां ज्ञानिनामग्रगण्यम् सकलगुणनिधानम् वानराणामधीशं रघुपतिप्रियभक्तं वातजातं नमामि घोष्पदीकृतवारासीं मसकीकृतराक्षसं रामायणमहामाला रत्नं वन्दे अनिलात्मजम् यत्र यत्र रघुनाथकीर्तनं तत्र तत्र कृतमस्तकाञ्जलिं भाष्पवारि परिपूर्णलोचनम् मारुतिं नमत राक्षसान्तकम् ॐ अस्य श्रीहनुमद्बडबालना स्तोत्रमन्त्रस्य श्रीरामचन्द्र ऋषिः श्रीबडबालना हनुमान् देवता मम समस्तरोगप्रशमनार्थम् आयुरारोग्यैश्वर्याभिवृद्ध्यर्धं समस्तपापक्षयार्धम् श्रीसीतारामचन्द्रप्रीत्यर्धम् हनुमन्बडबालनास्तोत्रजपमहं करिष्ये ॐ ह्रां ह्रीं ॐ नमो भगवते श्रीमहाहनुमते प्रकटपराक्रमसकलदिग्मण्डल यशो वज्रदेह रुद्रावतार लङ्कापुरी दहन उमा अनलमन्त्रबुददिबन्धन दशशिरः कृतान्तकसीतास्वासन वायुपुत्र अञ्जनीगर्भसम्भूत श्रीरामलक्ष्मणानन्दकर कपिसैन्यप्राकारसुग्रीवसहायकारण पर्वतोत्पाटन कुमारब्रह्मचारीन् गम्भीरनाद सर्वपापवारण सर्वज्वरोच्चाटन दाकिनी विध्वंसन ॐ ह्रां ह्रीं ॐ नमो भगवते महावीराय सर्वदुःखनिवारणाय ग्रहमण्डल सर्वभूतमण्डल सर्वपिशाचमण्डलोच्चाटनभूतज्वरैकाहिकज्वर द्व्याहिकज्वर त्र्याहिकज्वर चातुर्धिकज्वर सन्तापज्वर विषमज्वर तापज्वर महेश्वरज्वर वैष्णवज्वरान् छिन्दि छिन्दि बिन्दि बिन्दि यक्षराक्षसभूतप्रेतपिशाचान् उच्छाटय उच्छाटय ॐ <laughs> ह्रां ह्रीं नमो भगवते श्रीमहाहनुमते ॐ ह्रां ह्रीं ह्रूं ह्रैं ह्रौं ह्रः आं हां ॐ सौं येहि ॐ हं हं ॐ हं ॐ नमो भगवते श्रीमहानुमते श्रवणचक्षुर्भूतानाम् शाकिनी धाकिनी विषमदुष्टानां सर्वविषं हर हर आकाशं भुवनं भेदय भेदय छेदय छेदय मारय मारय शोषय सोषय मोहय मोहय ज्वालय ज्वालय प्राहारय, प्राहारय, सकलमायां भेदय भेदय ॐ ह्रां ह्रीं ॐ नमो भगवते महाहनुमते सर्वग्रहोच्छाटनपरबलं क्षोभय क्षोभय सकलबन्धनमोक्षणं குரு குரு குல்மசூல சர்வசூல நிர்மூலய நிர்மூலய நாகபாஷானந்த வாசுகி தச்சக கற்கோட்டக காளியான் யட்சகுல ஜிலகத विलगत रात्रिञ्चर दिवाचर सर्पान्निर्विषं कुरु कुरु स्वाहा राजभय चोरभय परयन्त्र परमन्त्र परतन्त्र परविद्या छेदय छेदय स्वमन्त्र स्वयन्त्र स्वविद्याः प्रकटय प्रकटय सर्वारिष्टान्नाशय नाशय सर्वशत्रून्नाशय नाशय असाध्यं साधय साधय हूं पट्